जय माता दी। जब शरीर रोगों से पीड़ित हो, मन भय और चिंता से घिरा हो और जीवन में बार बार कष्ट आ रहे हों, तब माँ दुर्गा की शरण ही सबसे बड़ा सहारा होती है। माँ दुर्गा जो प्रसन्न होने पर अपने भक्तों के सभी रोग दुख और संकट हर लेती हैं और रुष्ट होने पर भी मनचाहा फल प्रदान करने की सामर्थ्य रखती हैं। आज हम आपके लिए लेकर आए हैं माँ दुर्गा की यह अत्यंत शक्तिशाली स्तुति, जो रोगों का नाश करती है, भय दूर करती है और शरण में आए भक्तों की पूर्ण रक्षा करती है। अब मन को शांत करें, श्रद्धा और विश्वास के साथ माँ दुर्गा के इस दिव्य श्लोक का श्रवण करें। रोगान शेषान पहंसि तुष्टा, रुष्टा तु कामान सकलानभीष्टान्, त्वामाश्रितानां न विपन्नराणां, त्वामाश्रितां हास्यन्तां प्रयान्ति। रोगान् शेषान् पहंसि तुष्टा, रुष्टा तु कामान् सकलानभीष्टान्, त्वामाश्रितानां न विपन्नराणां, त्वामाश्रितां हास्यन्तां प्रयान्ति। रोगान् शेषान् पहंसि तुष्टा, रुष्टा तु कामान् सकलानभीष्टान्, त्वामाश्रितानां न विपन्नराणां, त्वामाश्रितां हास्यन्तां प्रयान्ति। रोगान् शेषान् पहंसि तुष्टा, रुष्टा तु कामान् सकलानभीष्टान्, त्वामाश्रितानां न विपन्नराणां, त्वामाश्रितां हास्यन्तां प्रयान्ति। रोगान् शेषान् पहंसि तुष्टा, रुष्टा तु कामान् सकलानभीष्टान्, त्वामाश्रितानां न विपन्नराणां, त्वामाश्रितां हास्यन्तां प्रयान्ति। रोगान् शेषान् पहंसि तुष्टा, रुष्टा तु कामान् सकलानभीष्टान्, त्वामाश्रितानां न विपन्नराणां, त्वामाश्रितां हास्यन्तां प्रयान्ति। रोगान् शेषान् पहंसि तुष्टा, रुष्टा तु कामान् सकलानभीष्टान्, त्वामाश्रितानां न विपन्नराणां, त्वामाश्रितां हास्यन्तां प्रयान्ति। रोगान् शेषान् पहंसि तुष्टा, रुष्टा तु कामान् सकलानभीष्टान्, त्वामाश्रितानां न विपन्नराणां, त्वामाश्रितां हास्यन्तां प्रयान्ति। रोगान् शेषान् पहंसि तुष्टा, रुष्टा तु कामान् सकलानभीष्टान्, त्वामाश्रितानां न विपन्नराणां, त्वामाश्रितां हास्यन्तां प्रयान्ति। रोगान् शेषान् पहंसि तुष्टा, रुष्टा तु कामान् सकलानभीष्टान्, त्वामाश्रितानां न विपन्नराणां, त्वामाश्रितां हास्यन्तां प्रयान्ति। रोगान् शेषान् पहंसि तुष्टा, रुष्टा तु कामान् सकलानभीष्टान्, त्वामाश्रितानां न विपन्नराणां, त्वामाश्रितां हास्यन्तां प्रयान्ति।
रोगान् शेषान् पहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रितां हास्यन्तां प्रयान्ति रोगान् शेषान् पहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रितां हास्यन्तां प्रयान्ति रोगान् शेषान् पहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रितां हास्यन्तां प्रयान्ति रोगान् शेषान् पहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रितां हास्यन्तां प्रयान्ति रोगान् शेषान् पहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रितां हास्यन्तां प्रयान्ति रोगान् शेषान् पहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रितां हास्यन्तां प्रयान्ति रोगान् शेषान् पहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रितां हास्यन्तां प्रयान्ति रोगान् शेषान् पहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रितां हास्यन्तां प्रयान्ति रोगान् शेषान् पहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रितां हास्यन्तां प्रयान्ति रोगान् शेषान् पहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रितां हास्यन्तां प्रयान्ति रोगान् शेषान् पहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रितां हास्यन्तां प्रयान्ति रोगान् शेषान् पहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रितां हास्यन्तां प्रयान्ति रोगान् शेषान् पहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रितां हास्यन्तां प्रयान्ति रोगान् शेषान् पहंसि तुष्टा
रुष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रितां हास्यन्तां प्रयान्ति रोगान् शेषान् पहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रितां हास्यन्तां प्रयान्ति रोगान् शेषान् पहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रितां हास्यन्तां प्रयान्ति रोगान् शेषान् पहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रितां हास्यन्तां प्रयान्ति रोगान् शेषान् पहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रितां हास्यन्तां प्रयान्ति रोगान् शेषान् पहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रितां हास्यन्तां प्रयान्ति रोगान् शेषान् पहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रितां हास्यन्तां प्रयान्ति रोगान् शेषान् पहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रितां हास्यन्तां प्रयान्ति रोगान् शेषान् पहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रितां हास्यन्तां प्रयान्ति रोगान् शेषान् पहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रितां हास्यन्तां प्रयान्ति रोगान् शेषान् पहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रितां हास्यन्तां प्रयान्ति रोगान् शेषान् पहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रितां हास्यन्तां प्रयान्ति रोगान् शेषान् पहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रितां हास्यन्तां प्रयान्ति रोगान् शेषान् पहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानां न
विपन्नराणां त्वामाश्रितां हास्यन्तां प्रयान्ति। रोगान् शेषान् पहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान्। त्वामाश्रितानां न विपन्नराणां त्वामाश्रितां हास्यन्तां प्रयान्ति। रोगान् शेषान् पहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान्। त्वामाश्रितानां न विपन्नराणां त्वामाश्रितां हास्यन्तां प्रयान्ति। रोगान् शेषान् पहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान्। त्वामाश्रितानां न विपन्नराणां त्वामाश्रितां हास्यन्तां प्रयान्ति। रोगान् शेषान् पहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान्। त्वामाश्रितानां न विपन्नराणां त्वामाश्रितां हास्यन्तां प्रयान्ति। रोगान् शेषान् पहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान्। त्वामाश्रितानां न विपन्नराणां त्वामाश्रितां हास्यन्तां प्रयान्ति। रोगान् शेषान् पहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान्। त्वामाश्रितानां न विपन्नराणां त्वामाश्रितां हास्यन्तां प्रयान्ति। रोगान् शेषान् पहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान्। त्वामाश्रितानां न विपन्नराणां त्वामाश्रितां हास्यन्तां प्रयान्ति। रोगान् शेषान् पहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान्। त्वामाश्रितानां न विपन्नराणां त्वामाश्रितां हास्यन्तां प्रयान्ति। रोगान् शेषान् पहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान्। त्वामाश्रितानां न विपन्नराणां त्वामाश्रितां हास्यन्तां प्रयान्ति। रोगान् शेषान् पहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान्। त्वामाश्रितानां न विपन्नराणां त्वामाश्रितां हास्यन्तां प्रयान्ति। रोगान् शेषान् पहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान्। त्वामाश्रितानां न विपन्नराणां त्वामाश्रितां हास्यन्तां प्रयान्ति। रोगान् शेषान् पहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान्। त्वामाश्रितानां न विपन्नराणां त्वामाश्रितां हास्यन्तां प्रयान्ति। रोगान् शेषान् पहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान्। त्वामाश्रितानां न विपन्नराणां त्वामाश्रितां हास्यन्तां प्रयान्ति।
रोगान् शेषानपहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रितां हास्यन्तां प्रयान्ति रोगान् शेषानपहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रितां हास्यन्तां प्रयान्ति रोगान् शेषानपहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रितां हास्यन्तां प्रयान्ति रोगान् शेषानपहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रितां हास्यन्तां प्रयान्ति रोगान् शेषानपहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रितां हास्यन्तां प्रयान्ति रोगान् शेषानपहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रितां हास्यन्तां प्रयान्ति रोगान् शेषानपहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रितां हास्यन्तां प्रयान्ति रोगान् शेषानपहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रितां हास्यन्तां प्रयान्ति रोगान् शेषानपहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रितां हास्यन्तां प्रयान्ति रोगान् शेषानपहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रितां हास्यन्तां प्रयान्ति रोगान् शेषानपहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रितां हास्यन्तां प्रयान्ति रोगान् शेषानपहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रितां हास्यन्तां प्रयान्ति रोगान् शेषानपहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रितां हास्यन्तां प्रयान्ति रोगान् शेषानपहंसि तुष्टा
रुष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नराणाम् त्वामाश्रितां हास्यन्तां प्रयान्ति रोगान् शेषान् पहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नराणाम् त्वामाश्रितां हास्यन्तां प्रयान्ति रोगान् शेषान् पहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नराणाम् त्वामाश्रितां हास्यन्तां प्रयान्ति रोगान् शेषान् पहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नराणाम् त्वामाश्रितां हास्यन्तां प्रयान्ति रोगान् शेषान् पहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नराणाम् त्वामाश्रितां हास्यन्तां प्रयान्ति रोगान् शेषान् पहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नराणाम् त्वामाश्रितां हास्यन्तां प्रयान्ति रोगान् शेषान् पहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नराणाम् त्वामाश्रितां हास्यन्तां प्रयान्ति रोगान् शेषान् पहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नराणाम् त्वामाश्रितां हास्यन्तां प्रयान्ति रोगान् शेषान् पहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नराणाम् त्वामाश्रितां हास्यन्तां प्रयान्ति रोगान् शेषान् पहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नराणाम् त्वामाश्रितां हास्यन्तां प्रयान्ति रोगान् शेषान् पहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नराणाम् त्वामाश्रितां हास्यन्तां प्रयान्ति रोगान् शेषान् पहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नराणाम् त्वामाश्रितां हास्यन्तां प्रयान्ति रोगान् शेषान् पहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नराणाम् त्वामाश्रितां हास्यन्तां प्रयान्ति रोगान् शेषान् पहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानां न
विपन्नराणां त्वामाश्रितां हास्यन्तां प्रयान्ति रोगान् शेषान् पहंसि तुष्टा रुष्टा तु कामान् सकलान् अभीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रितां हास्यन्तां प्रयान्ति रोगान् शेषान् पहंसि तुष्टा रुष्टा तु कामान् सकलान् अभीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रितां हास्यन्तां प्रयान्ति रोगान् शेषान् पहंसि तुष्टा रुष्टा तु कामान् सकलान् अभीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रितां हास्यन्तां प्रयान्ति रोगान् शेषान् पहंसि तुष्टा रुष्टा तु कामान् सकलान् अभीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रितां हास्यन्तां प्रयान्ति रोगान् शेषान् पहंसि तुष्टा रुष्टा तु कामान् सकलान् अभीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रितां हास्यन्तां प्रयान्ति रोगान् शेषान् पहंसि तुष्टा रुष्टा तु कामान् सकलान् अभीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रितां हास्यन्तां प्रयान्ति रोगान् शेषान् पहंसि तुष्टा रुष्टा तु कामान् सकलान् अभीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रितां हास्यन्तां प्रयान्ति रोगान् शेषान् पहंसि तुष्टा रुष्टा तु कामान् सकलान् अभीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रितां हास्यन्तां प्रयान्ति रोगान् शेषान् पहंसि तुष्टा रुष्टा तु कामान् सकलान् अभीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रितां हास्यन्तां प्रयान्ति रोगान् शेषान् पहंसि तुष्टा रुष्टा तु कामान् सकलान् अभीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रितां हास्यन्तां प्रयान्ति रोगान् शेषान् पहंसि तुष्टा रुष्टा तु कामान् सकलान् अभीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रितां हास्यन्तां प्रयान्ति रोगान् शेषान् पहंसि तुष्टा रुष्टा तु कामान् सकलान् अभीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रितां हास्यन्तां प्रयान्ति रोगान् शेषान् पहंसि तुष्टा रुष्टा तु कामान् सकलान् अभीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रितां हास्यन्तां प्रयान्ति
रोगान् शेषान् पहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रितां हास्यन्तां प्रयान्ति रोगान् शेषान् पहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रितां हास्यन्तां प्रयान्ति रोगान् शेषान् पहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रितां हास्यन्तां प्रयान्ति रोगान् शेषान् पहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रितां हास्यन्तां प्रयान्ति रोगान् शेषान् पहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रितां हास्यन्तां प्रयान्ति रोगान् शेषान् पहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रितां हास्यन्तां प्रयान्ति रोगान् शेषान् पहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रितां हास्यन्तां प्रयान्ति रोगान् शेषान् पहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रितां हास्यन्तां प्रयान्ति रोगान् शेषान् पहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रितां हास्यन्तां प्रयान्ति रोगान् शेषान् पहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रितां हास्यन्तां प्रयान्ति रोगान् शेषान् पहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रितां हास्यन्तां प्रयान्ति रोगान् शेषान् पहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रितां हास्यन्तां प्रयान्ति रोगान् शेषान् पहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रितां हास्यन्तां प्रयान्ति रोगान् शेषान् पहंसि तुष्टा
रुष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नराणाम् त्वामाश्रितां हास्यन्तां प्रयान्ति रोगान् शेषान् पहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नराणाम् त्वामाश्रितां हास्यन्तां प्रयान्ति रोगान् शेषान् पहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नराणाम् त्वामाश्रितां हास्यन्तां प्रयान्ति रोगान् शेषान् पहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नराणाम् त्वामाश्रितां हास्यन्तां प्रयान्ति। आज आपने माँ दुर्गा की इस पावन और रक्षक स्तुति का श्रवण किया। रोगान् शेषान् पहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नराणाम् त्वामाश्रिता हास्यतां प्रयान्ति। यह श्लोक उन सभी के लिए वरदान है जो रोग, भय, कष्ट या अनिश्चितता से गुजर रहे हैं। यदि आप इसे श्रद्धा से प्रतिदिन 3, 7 या 11 बार सुनते या पाठ करते हैं तो माँ दुर्गा की रक्षा शक्ति आपके जीवन को सुरक्षित और स्थिर बनाती है। यदि यह वीडियो आपको शांति, सकारात्मक ऊर्जा दे तो लाइक करें, कमेंट में लिखें जय माँ दुर्गे और इसे अपने परिवार व प्रियजनों के साथ अवश्य शेयर करें। चैनल दिव्य शक्तियाँ को सब्सक्राइब करें ताकि ऐसे ही रक्षक और सिद्ध स्तोत्र आपको निरंतर प्राप्त होते रहें। माँ दुर्गा आप पर सदा अपनी कृपा बनाए रखें। जय माता दी।